श्रीगणेशाय नमः अस्य श्री रक्षास्तोत्र मन्त्रस्य बुधकौशिक ऋषिः अनुष्टुप्छन्दः श्रीसीतारामचन्द्रो देवता सीताशक्तिः श्रीमद्धनुमान् कीलकम् श्रीरामचन्द्र प्रीत्यर्थे श्रीराम रक्षास्तोत्र जपे विनियोगः ध्यानम् ध्यायेदाजानुबाहुम् धृतशरधनुषम् बद्धपद्मासनस्थम् पीतम् वासोऽवसानम् नव स्पर्धिनेत्रम् प्रसन्नम् माङ्कारूढसीता मुखकमलमिलल्लोचनम् नीरदाभम् नानालङ्कारदीप्तम् दधतमुरुजटामण्डलम् रामचन्द्रम् चरितम् रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरम् पुंसाम् महापातकनाशनम् ध्यात्वा लीलोत्पलश्यामम् रामम् राजीवलोचनम् जानकी लक्ष्मणो वेदम् जटामुकुटमण्डितम् सासि तूणधनुर्बाणपाणिम् स्वलीलया आविर्भूतमजम् विभुम् राम रक्षाम् पठेत् प्राज्ञः पापभीम् सर्वकामदाम् मे राघवः पातु भालम् दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्र प्रियश्रुती पातु पातुमखत्राता मुखम् सौमित्रिवत्सलः जिह्वाम् विद्यानिधिः पातु कण्ठम् भरत वन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेश कार्मुकः करौ सीतापतिः पातु हृदयम् जामदन्यजित् मध्यम् पातु खरध्वंसी नाभिम् जाम्बवदाश्रयः सुग्रीवेशः कटी पातु सक्थिनी हनुमत् प्रभुः पातु रक्षः कुलविनाशकृत् जानुनी रेतु पातु जङ्घे दश पादौ विभीषण पातु रामोऽखिलम् वपुः रामम् दुर्वादलश्यामं पद्माक्षम् पीतवाससम् स्तुवन्ति नामभिर्दिर्मैः न ते संसारिणो नराः रामम् लक्ष्मण पूर्वजम् रघुवरम् सीतापतिम् सुन्दरम् काकुत्स्थम् करुणार्णवम् गुणनिधिम् विप्रियम् धार्मिकम् राजेन्द्रम् सत्यसन्धम् दशरथतनयम् श्यामलम् शान्तमूर्तिम् वन्दे लोकाभिरामम् रघुकुलतिलकम् राघवम् रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पदये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरण श्री कर्कश राम राम श्रीराम राम शरणम् श्री भव राम राम श्रीराम राम, राम रामेति रमे रामे मनोरमे सहस्र नाम तत्तुल्यम् राम नाम वरानने इति श्रीबुध कौशिक विरचितम् श्रीरामरक्षास्तोत्रम् सम्पूर्णम् <laughs>